डियर स्टूडेंट, साहित्यम कंपटीशन क्लासेस यूट्यूब चैनल पर आपका स्वागत है। PGTTCE 2023 मास्टर वर्जन आंसर की संस्कृत विषय की पीजीटी संस्कृत का जो है एग्ज़ाम कोड एग्ज़ाम टाइम 29/8/2023। ये मास्टर आंसर की है JSSC PGT की फाइनल अर्थात मास्टर। आइए देखते हैं इसका जो है एक एक प्रश्न का हल। पहला प्रश्न है, बुद्धचरित महाकाव्य साख्येषु किमाख्यः राजा बभूव। इसमें शुद्धोधन सही है। क्वेश्चन नंबर 2, बुद्धचरिते देवनाथ अनु ने कस्मिन् वने राज्ञी वस्तुम इच्छाम कृतवती लुम्बिनी नाम्नी। क्वेश्चन नंबर 3, स्वप्नवासव दत्ते यौगंधरायणः कः मंत्री। स्वप्नवासव दत्ते यौगंधरायणः कः मंत्री। स्वप्नवासव दत्ते पद्मावती का द्वितीय राज्ञः द्वितीय महिषी। शकुन्तलायाः पितुः नाम किं कण्वः। अभिज्ञान शाकुन्तले कति अंकाः सन्ति 7। कुमार संभवे हिमालयः पृथिव्याः किमिति वर्णितः मानदण्डः। कुमार संभवे उमेति का वर्णिता पार्वती। उत्तर रामचरिते कः विशिष्यते भवभूति। उत्तर रामचरिते राज्ञः दशरथस्य कन्या का इति प्रोक्तम् अस्ति शान्ता। मुद्रा राक्षसे चंद्रगुप्तस्य प्रतिद्वन्द्वी कः मलयकेतुः। मुद्रा राक्षसस्य मंगलाचरणे कः प्रार्थितः कविना शिवः। नैषधीय चरिते कयोः चरितं वर्णितम् अस्ति नल दमयन्त्योः। नैषधीय चरिते प्रथम सर्गे सितच्छत्रित कीर्तिमण्डलः कः आसीत् नलः। नीति शतके प्रथमायाः पद्धतेः नाम किं मूर्ख निंदा। नीति शतके ब्रह्मा अपि कम न रंजयति नरम। कादम्बरी ग्रंथस्य रचयिता कः बाणः। कादम्बरी कीदृशं गद्य काव्यम् अस्ति कथारूपम्। हर्षचरिते आदिमे अध्याये द्वये कस्य चरितं वर्णितम् अस्ति बाणभट्टस्य। हर्षचरिते कस्य राज्ञः वर्णनं कृतम् अस्ति हर्षवर्धनस्य। बुद्धचरिते राज्ञः सिद्धार्थस्य आत्मजस्य राजकुमारस्य नाम किं पुत्रः। बुद्धचरिते राजकुमारः कैः युक्तं चन्दनम् आरुरोह तुर्गये। बुद्धचरिते राजकुमारः कस्मात् अवतीर्य नृपमभ्यगच्छत् प्रासाद पृष्ठात्। स्वप्नवासव दत्ते वासव दत्तायाः उपमाता का वसुंधरा। स्वप्नवासव दत्ते वसंतकः कः विदूषकः। स्वप्नवासव दत्ते पुत्रः पितुर्जनित रोष इवास्म भीतः इति केन उक्तं राज्ञा। अभिज्ञान शाकुन्तले भर्तृबहुमता भाव इति केन उक्तं काश्यपेन। अभिज्ञान शाकुन्तले गौतमी का परिव्राजिका। अर्थो हि कन्या परकीय एव इति केन उक्तं काश्यपेन। उत्तर रामचरिते पुटपाक प्रतीकासो रामस्य करुणो रसः।
उत्तर रामचरिते तमेव ननु कल्याणी संजीवय जगत्पतिम इति तमसा काम वदति सीताम तमसा सीतां वदति। उत्तर रामचरिते तव स्नेहार्ध शीतलः स्पर्शः किमिव अस्ति इति रामेण सीतां प्रत्युक्तम् मूर्तः प्रसादः। नीति सत्के कीदृशं नरं ब्रह्मापि न रंजयति ज्ञानलौ दुर्विदग्धं ब्रह्मापि नरं न रंजयति। नीति सत्के विधात्रा अज्ञतायाः छादनं किं विनिर्मितं मौनम्। नीति सत्के कीदृशः जन्तुः परिग्रह फलगुतां न गणयति क्षुद्रः क्षुद्रः जन्तुः परिग्रह फलगुतां न गणयति। कादम्बर्यां चन्द्रापीडस्य राज्याभिषेकं कर्तुं कस्य इच्छा अभवत् तारापीडस्य। सुखनाशस्यनुसारं शास्त्रप्रक्षालितबुद्धिरपि कदा कालुष्यम् आपनोति यौवनारम्भे। न परिचयं रक्षति नाभिजनम् ईक्षते इति उक्तिरियं कस्य वर्णनं करोति लक्ष्म्याः निन्दनस्य। आचार्य कौटिल्यस्य प्रथमाधिकरणे प्रथम प्रकरणे द्वितीयाध्यायस्य नाम किं विद्यासमुद्देशः। सर्वविद्यानां प्रदीपः किम् आन्वीक्षिकी। औषनशाः कति विद्याः इति मानयति एका। अमात्यवर्गः कान् उपादयेत् अमात्यवर्गः कान् उपादयेत् गूढ़पुरुषान् परमर्मज्ञः प्रगल्भः छात्रः कः कापटिकः। कति संस्था प्रकीर्तिताः पंच। कर्षकः वृत्तिक्षीणः प्रज्ञा शौचयुक्तः कः गृहपतिक व्यंजनः। कस्यां सर्वविद्यारम्भाः प्रतिबद्धाः सन्ति दण्डनीत्याम्। गूढ़म् इष्टं किम् आहारम्। मुंडः जटिलो वा वृत्तिकामः कः तापस व्यंजनः। मेघदूते कति भागाः सन्ति द्वौ। मेघदूते यक्षः कस्मिन् अद्रौ अबला विप्रयुक्तः चित्रकूटे। रघुवंशस्य प्रथम सर्गे कवि कालिदासः कस्य अन्वयं वक्ष्यते रघूणाम्। रघुवंशे कीदृशं मंगलम् आचरति ग्रंथकारः नमस्कारात्मकः। किरातार्जुनीयं कीदृशं काव्यमस्ति पद्यम्। किरातार्जुनीये ईश्वरात् अर्जुनेन किं नामकम् अस्त्रं प्राप्तं पाशुपतम्। प्रबोध चंद्रोदय नाटकं किं मतम् अवलंब्य विनिर्मितम् अद्वैत मतम्। प्रबोध चंद्रोदय नाटके कति अंकाः सन्ति 60। प्रबोध चंद्रोदय नाटक में 6 अंक हैं। मेघदूते मघोनः प्रकृति पुरुषः कः मेघः। यक्षेश्वराणां वसति का अलकापुरी। तामार्ताः चेतना चेतनेषु कथं भवति ताः चेतना चेतनेषु कथं भवति प्रकृति कृपणाः। किरातार्जुनीये 4 चक्षुषः कः प्रभवः। किरातार्जुनीये न बाधतेस्य त्रिगणः परस्परम् इत्यत्र त्रिगणः कः धर्मार्थ कामाः।
किरातार्जुनीये युधिष्ठिरः दुर्योधनस्य राज्यपरिपालनं ज्ञातुं कं प्रेषितवान्। चारम चारम साहित्यशास्त्रस्य आधारभूतः ग्रन्थः कः। नाट्यशास्त्रम्। वक्रोक्ति सिद्धान्तस्य प्रवर्तकः कः। कुन्तकः। काव्यादर्श ग्रन्थस्य रचयिता कः। दण्डी। रीतिरात्मा काव्यस्य इति केन प्रतिपादितं। वामनेन। भरत मुनि विरचित नाट्यशास्त्रे कति अध्यायाः सन्ति। 37। ध्वन्यालोकस्य कर्ता कः। आनन्दवर्धनः। अप्पय दीक्षित विरचितस्य अलङ्कार ग्रन्थस्य नाम किम्। कुवलयानन्दः। काव्यस्य आत्मा अलङ्कारः इति कस्य मतः। भामहस्य। माघ विरचित महाकाव्यं किम्। शिशुपालवधम्। सूर्यशतक इत्यस्य कर्ता कः। मयूरकविः। लीलासुकेन विरचितः ग्रन्थः श्रीकृष्ण कर्णामृतम्। कालिदासेन रचितेषु नाटकेषु अन्यतमं किम्। मालविकाग्निमित्रम्। मधुरा विजयम् इति ग्रन्थस्य रचयिता कः। गंगादेवी। भागवतम् आधारीकृत्य भासरचितं नाटकं किम्। बालचरितम्। भागवतम् आधारीकृत्य भास विरचितं नाटकं किम्। बालचरितम्। नाटक चक्रवर्ती इति कस्य नाम। भासस्य। भर्तृहरिणा विरचितस्य ग्रन्थस्य नाम। नीतिशतकम्। वैदिक काले गद्यभागाः कस्य संहितायाः स्वीकृताः। यजुर्वेद संहितायाः। चंपू नाम किम्। गद्यपद्योभयमयम्। उपमा प्रयोगे प्रसिद्धः कः। कालिदासः। बुद्धचरितं केन प्रणीतम्। बुद्धचरितं केन प्रणीतम्। अश्वघोषेण। करुण रस प्रधानं नाटकं किम्। उत्तररामचरितम्। बृहत्कथायाः ग्रन्थः कः। गुडाढ्यः। अश्वघोषेण विरचितस्य महाकाव्यस्य नाम किम्। अश्वघोषेण विरचितस्य महाकाव्यस्य नाम किम्। इसमें जो है इस क्वेश्चन का उत्तर देखिए लिखा है द क्वेश्चन इज कैंसल्ड गिवन बेनिफिट टू ऑल। हितोपदेशे कति भागाः सन्ति। 4। नास्तिक दर्शनेषु अन्यतमं किम्। बौद्धम्। बौद्धम्। सांख्यकारिका ग्रन्थस्य कर्ता कः। ईश्वर कृष्णः। बौद्ध दर्शने अधिकाः ग्रन्थाः कस्यां भाषायां रचिताः सन्ति। पाली भाषायां। पाली भाषायां। विवाहात् अनन्तरं प्रथमं कर्तव्यस्य संस्कारस्य नाम किम्। गर्भाधानम्। चातुर्वर्णे द्वितीयः वर्णः कः। क्षत्रियः। भारतस्य प्रतिष्ठयोः मध्ये अन्यतरा का संस्कृत भाषा। ऋणं कृत्वा घृतं पीबेत् इति कस्य दर्शनं वचनम् इदं। चार्वाकस्य। कतमं दर्शनं षट् प्रमाणानि अङ्गीकरोति। वेदान्तः। पूर्वमीमांसायाः किं विचार्यते। कर्म। वेदांत शास्त्रे प्रस्थानत्रयेषु अन्यतमं किम्। भगवद्गीता। द्वैत वेदान्ते मोक्षः कस्य प्रसादेन सिद्धयति। विष्णोः।
चार्वाक मतस्य प्रवर्तकः कः? बृहस्पतिः। वैश्यः कीदृशं कार्यं करोति? वाणिज्यम्। संस्कारेषु अन्तिमतया क्रियमाणस्य संस्कारस्य नाम किम्? अंत्येष्टिः। भारतीय नृत्य प्रकारे शास्त्रीय नृत्य प्रभेदे केरल प्रदेशस्य नृत्य प्रभेदं किं? कथकली। भारतीय पुरुषाणां साम्प्रदायिकं वेशभूषं किं? वेष्टिः। वेदांत शास्त्रस्य सूत्रकारः कः? बादरायणः। वैशेषिक दर्शनस्य प्रवर्तकः कः? कणादः। ब्राह्मणस्य कस्मिन् वयसि उपनयन संस्कारः कर्तव्यः? अष्टमे। उपनयन संस्कारे कस्य उपदेशः क्रियते? ब्रह्मोपदेशः। विशिष्टाद्वैत वेदान्तस्य प्रवर्तकः कः? श्रीरामानुजाचार्यः। श्रीरामानुजाचार्यः। पूर्वमीमांसा शास्त्रस्य प्रवर्तकः कः? जैमिनी। सप्तपदार्थाः कस्मिन् दर्शने अङ्गीक्रियते? वैशेषिके। भगवद्गीतायां विद्यमानाः अध्यायाः कति? 18। भगवद्गीता महाभारते कस्मिन् पर्वणि पठिता अस्ति? भीष्मे। यमः नचिकेताय प्रथमेन वरेण किं दत्तवान्? पितुः सौमनस्यम्। कठोपनिषदि वाजश्रवाः लौकिककीर्तेः कं यज्ञम् आरब्धवान्? विश्वजित् यज्ञम् आरब्धवान्। मृच्छकटिकं कीदृशं रूपकम् अस्ति? प्रकरणम्। मृच्छकटिके कयोः प्रेम वर्णितम् अस्ति? चारुदत्त वसन्तसेनयोः। शिशुपाल वधस्य रचयिता कः? माघः। शिशुपालः कस्य सम्मानं द्रष्टुं न अशक्नोत्? कृष्णस्य। कल्हड़ः कृतिः का? राजतरङ्गिणी। राजतरङ्गिण्यां कस्य राज्ञाम् इतिहासः वर्णितः? कश्मीरस्य। दण्डिनः सुप्रसिद्धं गद्यकाव्यं किं? दशकुमारचरितम्। मगधदेशस्य राजकुमारस्य नाम किं? राजवाहनः। बुद्धेः अपेक्षया महान् परः कः? आत्मा। गूढ़ः आत्मा कैः दृश्यते? सूक्ष्मदर्शिभिः। उत्तिष्ठत् जाग्रत् कान् प्राप्य निबोधत्? वरान् प्राप्य निबोधत्। सम दुख सुखम धीरम कस्मै कल्पते? अमृतत्वाय। इमे देहाः कीदृशाः? अन्तवन्तः। अव्यक्तः अचिन्त्यः अविकार्यश्च कः? आत्मा। संस्कृतं कीदृशी भाषा अस्ति? प्रकृति प्रत्यय समवाय शक्ता। समवाय शक्ता। द्राविडादि भाषासु पदानि कस्याः भाषायाः संगृह्यन्ते? संस्कृतम्। कस्मात् वंशात् संस्कृत भाषा समुत्पन्ना इति उच्यते? इंडो जर्मनिक वंशात्। आर्यन भाषासु इदं नास्ति? तेलुगु। ऐस्लेटिक भाषायाः उदाहरणं किम् अस्ति? चाइनीज। शब्दोत्पत्ति विपरिणाम प्रकार विचारः किम् इति उच्यते? ओनोलॉजी। डायलेक्ट्स नाम किम्? सोदर भाषा। आर्यन भाषायाः नामान्तरं किम्? इंडो इरानियन।
गीतिमय्यां भाषायां के एव सन्ति चेष्टाः। गीतिमय्याः भाषायाः उदाहरणं किम् अस्ति? मार्जारवः। जनानां परस्परम् आशयविनिमयः इति कस्य प्रयोजनं भाषायाः? बालचेष्टितैः व्यवह्रियमाणा भाषा का चेष्टित भाषा? चेष्टामयी भाषा उद्भूत इत्यत्र कः प्रमाणं भवति? चार्ल्स डार्विन। भाषा सामान्यस्य अनुकरणमूलम् इति मतस्य प्रवर्तकः कः? मैक्स मूलर। अनुकरण सादृश्य प्रधाना भाषा का चेष्टित भाषा? प्राणि शब्दानुकरणं मतं किं? वाव वाव मतम्। लैटिन ग्रीक भाषापेक्षयापि संस्कृतस्यैव उत्कर्षत्वं कः भाषाशास्त्रज्ञः प्रतिपादयति? सर विलियम जोन्स। मोनोसिल्बिक भाषासु का भाषा न अंतर्भवति? मोनोसिलेबिक लैंग्वेज का भाषा न अंतर्भवति? हिब्रू। सोदर भाषासु का अंतर्भवति? संस्कृतम। इंडो यूरोपियन भाषासु शतम भाषागणे का अंतर्भवति? अर्मेनियन। भाषाणाम् ऐतिहासिकम् अध्ययनं नाम किम्? कंपैरेटिव फिलोलॉजी। भाषाशास्त्रस्य प्रधानतया कति विभागाः सन्ति? 4। पद निष्पत्ति विचार विभागस्य नाम किम्? मॉर्फोलॉजी।